Hare Krishna. We are learning Mukundamala Stotram. We have completed 33 verses. Today we will learn from Sutra 34 or verse 34 onwards. Repeat after me. Chetaha चेताः Chintaya चिन्तय Kirtayasva. कीर्तयन्तः आप ठीक तरह से सुनकर बोलना. Somebody said Kirtayantah. Kirtayasva कीर्तयस्व Rasane रसने Namri नम्री Bhava भव Tvam त्वं Shiraha शिरः Hastau हस्तौ Anjali Samputam सम्पुतं Rachayatam रचयतं Vandasva वन्दस्व Dirgham दीर्घं Vapuhu वपुः Atman आत्मन् Samshraya संश्रय Darika पुण्डरीकः Nayanam नयनं Naga नाग La Indra इन्द्र Titam स्थितं Dhanyam धन्यं Punyatamam पुण्यतमं Tat Eva तदेव Paramam परमं Daivam Hi दैवमिहि Sat Siddhaye. सत्सिद्धये Line by line. Chetas Chintaya Kirtayasva Rasane Namri Bhava Tvam Siraha. चिन्तय कीर्तयस्वरशने नम्रि भव त्वं शिरो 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 लिखा है लेकिन शिरः शिरह बोल. शिरः हस्तावंजलि संपुटम रचयतम वंदस्व दीर्घम वपुहु. हस्तावञ्जलि सम्पुटं रचयतं वन्दस्व दीर्घवपुः आत्मन संश्रय पुंडरीक नयनम नागाचलेन्द्र स्थितम. आत्मसंश्रय पुण्डरीकनयनं नागाचलेन्द्रस्थितम् धन्यम पुण्यतमं तदेव परमं दैवं हि सत्सिद्धये. धन्यं पुण्यतमं तत् एव परमं दैवहितसिद्धये. Two lines at a time. चेतश्चिन्तय कीर्तयस्व रसने नम्री भवत्वं शिरः. हस्तावंजलि संपुटं रचयतं वंदस्व दीर्घं वपुः. चिन्तय कीर्तयश्च रचने नम्रि भवत्वं शिरः. हस्ताव अंजलि संपुटं रचयनं वन्दस्व दीर्घवपुः आत्मन संश्रय पुंडरीक नयनम नागाचलेन्द्र स्थितम. धन्यम पुण्यतमं तदेव परमं दैवं हि सत्सिद्धये.
आत्मन संशय पुण्डरीकनयनं नागाचलेन्द्रस्थितं धन्यं पुण्यात्मं तदेव परमं दैवं हि सत्सिद्धये। पूरा श्लोक। चेतश्चिन्तय कीर्तयस्वरसने नम्रीभवत्वं शिरः हस्तावञ्जलिसम्पुटं रचयतं वन्दस्व दीर्घं वपुः आत्मन् संश्रय पुण्डरीकनयनं नागाचलेन्द्रस्थितं धन्यं पुण्यतमं तदेव परमं दैवं हि सत्सिद्धये। चेतश्चिन्तय कीर्तयस्व रसने नम्रीभवत्वं शिरः हस्तावञ्जलिसम्पुटं रचयतं वन्दस्वं दीर्घवपुः आत्मनः संश्रय पुण्डरीकनयनं नागाचलेन्द्रस्थितं धन्यं पुण्यतमं तदेव परमं दैवं हि सत्सिद्धये। ट्रांसलेशन देखेंगे। O mind, think of the lotus-eyed Lord who reclines on the mountain like serpent Ananta. O tongue, glorify him. O head, bow down to him. O hands, join your palms in supplication to him. O body, offer outstretched obeisance to him. O heart, take full shelter of him. That Supreme Lord is the topmost deity. It is He alone who is all auspicious and supremely purifying. He alone who awards eternal perfection. Beautiful shloka. Let us learn it line by line. Prabhuji, show the shloka. मैं आगे गए, आप पीछे जाना। What happened, Prabhu? Yes. चेतश्चिन्तय कीर्तय स्वरसने नम्रीभवत्वं शिरः बहुत कम लोगों का कम आवाज में आवाज आ रहा है। रिपब्लिक डे में बिजी हो गए सब लोग। चेतश्चिन्तय कीर्तय स्वरसने नम्रीभवत्वं शिरः चेतश्चिन्तय कीर्तयस्वरसने नम्रीभवत्वं शिरः हस्तावञ्जलिसम्पुटं रचयतं वन्दस्व दीर्घं वपुः हस्तावञ्जलिसम्पुटं रचयतं वन्दस्व दीर्घं वपुः हस्तावञ्जलिसम्पुटं रचयतं वन्दस्व दीर्घं वपुः हस्तावञ्जलिसम्पुटं रचयतं दीर्घं वपुः। वपुः है, वपुः नहीं, वपुः। आत्मन् संश्रय पुण्डरीकनयनं नागाचलेन्द्रस्थितम्
आत्मं संश्रय पुण्डरीकानयनं पुण्डरीकानयनं नागाचलेन्द्रस्थितम् आत्मन् संश्रय पुण्डरीकनयनं नागाचलेन्द्रस्थितम् आत्मसंश्रय पुण्डरीकानयनं नागाचलेन्द्रस्थितम् धन्यं पुण्यतमं तदेव परमं दैवं हि सत्सिद्धये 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 two lines together. चेतश्चिन्तय कीर्तय स्वरसने नम्रीभवत्वं शिरः हस्तावञ्जलिसम्पुटं रचयतं वन्दस्व दीर्घं वपुः चेतश्चिन्तय कीर्तय स्वरसने नम्रीभवत्वं शिरः हस्तावञ्जलिसम्पुटं रचयतं वन्दस्व दीर्घं वपुः हस्तावञ्जलिसम्पुटं जयतं वन्दस्व दीर्घं वपुः आत्मन् संश्रय पुण्डरीकनयनं नागाचलेन्द्रस्थितम् धन्यं पुण्यतमं तदेव परमं दैवं हि सत्सिद्धये संश्रय पुण्डरीकनयनं नागाचलेन्द्रस्थितम् धन्यं पुण्यतमं तदेव दैवं हि सत्सिद्धये आत्मन् संश्रय पुण्डरीकनयनं नागाचलेन्द्रस्थितम् धन्यं पुण्यतमं तदेव परमं दैवं हि सत्सिद्धये आत्मन् संश्रय पुण्डरीकनयनं नागाचलेन्द्रस्थितम् धन्यं पुण्यतमं तदेव परमं दैवं हि सत्सिद्धये पूरा श्लोक अच्छी तरह से सुनकर अच्छी तरह से दोहराना चेतश्चिन्तय कीर्तय स्वरसने नम्रीभवत्वं शिरः हस्तावञ्जलिसम्पुटं रचयतं वन्दस्व दीर्घं वपुः आत्मन् संश्रय पुण्डरीकनयनं नागाचलेन्द्रस्थितम् धन्यं पुण्यतमं तदेव परमं
दैवं हि सत्सिद्धये कीर्तयकीर्त्यस्वरसनेन नम्रीभवतं शिरः हस्तावञ्जलि हस्तावञ्जलिसम्पुटं रचयतं दीर्घं वन्दस्यतं संश्रयं वन्दस्यं पुण्डरीकनयनं नागाचलेन्द्रस्तं नयनं पुण्यं पुण्यतमं दैवं हि सत्सिद्धये तव एव परमं दैवं हि सत्सिद्धये। One more attempt. चेतश्चिन्तय कीर्तय स्वरसनेनम्री भवत्वं शिरः हस्तावञ्जलिसम्पुटं रचयतं वन्दस्व दीर्घं वपुः आत्मन् संश्रय पुण्डरीकनयनं नागाचलेन्द्रस्थितम् धन्यं पुण्यतमं तदेव परमं दैवं हि सत्सिद्धये कीर्त्यस्वरसनेन नम्रीभवतं शिरः हस्तावञ्जलिसम्पुटं आत्मन् संश्रय पुण्डरीकनयनं नागाचलेन्द्रस्थितं पुण्यं पुण्यतमं देव परमं दैवं हि सत्सिद्धये दैवं हि सत्सिद्धये। सूत्र नंबर 35 शृण्वन् जनार्दन कथा गुण कीर्तनानि देहे न यस्य पुलक उद्गम रोम राजिः न उत्पद्यते नय नयोः विमल अम्ब माला धिक् तस्य जीवितम् अहो पुरुष अधमस्य शृण्वन् जनार्दन कथा गुण कीर्तनानि देहे न यस्य पुलकोद्गम रोमराजिः नोत्पद्यते नयनयोर्विमलाम्बुमाला धिक् तस्य जीवितम् अहो पुरुषाधमस्य शृण्वन् जनार्दन कथा गुण कीर्तनानि देहेन यस्य पुलकोद्गम रोमराजिः
शृण्वन् शृण्वन् जनार्दन जनार्दन कथा गुणकीर्तनानि देहेन देहेन यस्य पुलकोदगम् राजिः पुलकोत्तम रोमराजिः नोत्पद्यते नयनयोर्विमलाम्बुमाला धिक्तस्य जीवितम् अहो पुरुषाधमस्य नोत्पद्यते नयनो विमलाम्बुमाला धिक्तस्य जीवितम् अहो पुरुषाधमस्य पूरा श्लोक शृण्वन् जनार्दन कथा गुणकीर्तनानि देहेन यस्य पुलकोद्गमरोमराजिः नोत्पद्यते नयनयोर्विमलाम्बुमाला धिक्तस्य जीवितम् अहो पुरुषाधमस्य शृण्वन् जनार्दन कथा गुणकीर्तनानि देहेन यस्य नोत्पद्यते विमलाम्बुमाला जीवितम् अहो पुरुषाधमस्य Translation. One who hears description of Lord Janardana's pastimes and glorious qualities, but whose bodily hair fails to bristle in ecstasy, and whose eyes fail to flood with tears of pure love. Such a person is indeed the most degraded rascal. What a condemned life he leads. Lalsekara Alvar is very harsh on not feeling about the Lord. Shrunvan Janardana Katha Guna Kirtanani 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 Dehena Yasya Pulakod Gamaromarajihi Dehena Yasya Pulakod Dehena Yasya Pulakod Gamaromarajihi Dehena Yasya Pulakod Gamaromarajihi Notpadyate Nayanayor Vimalambumala Notpadyate Nayanayor Vimalambumala Notpadyate Nayanayor Vimalambumala Notpadyate Nayanayor Vimalambumala Diktasya Jivitam Aho Purushadhamasya Diktasya Jivitam Aho Purushadhamasya Diktasya Jivitam Aho Purushadhamasya Diktasya Jivitam Aho Purushadhamasya Two lines. Shrunvan Janardana Katha Guna Kirtanani Dehena Yasya Pulakod Gamaromarajihi Shrunvan Janardana Katha Gunakartanani Dehena Yasya Pulakod Gamaromarajihi
राजिः शृण्वन् जनार्दन कथा गुणकीर्तनानि देहेन यस्य पुलकोद्गमरोमराजिः जनार्दन कथा गुणकीर्तनानि देहेन नोत्पद्यते नयनयोर्विमलाम्बुमाला धिक्तस्य जीवितम् अहो पुरुषाधमस्य नोत्पद्यते नयनयोर्विमलाम्बुमाला दीक्षस्य जीवितम् अहो पुरुषाधमस्य नोत्पद्यते नयनयोर्विमलाम्बुमाला धिक्तस्य जीवितम् अहो पुरुषाधमस्य नोत्पद्यते नयनयोर्विमलाम्बुमाला दीक्षस्य जीवितम् अहो पुरुषाधमस्य पूरा श्लोक शृण्वन् जनार्दन कथा गुणकीर्तनानि देहेन यस्य पुलकोद्गमरोमराजिः नोत्पद्यते नयनयोर्विमलाम्बुमाला धिक्तस्य जीवितम् अहो पुरुषाधमस्य गुणकीर्तनानि देहेन यस्य पुलकोद्गमरोमराजिः नोत्पद्यते नयनयोर्विमलाम्बुमाला शृण्वन् जनार्दन कथा गुणकीर्तनानि देहेन यस्य पुलकोद्गमरोमराजिः नोत्पद्यते नयनयोर्विमलाम्बुमाला धिक्तस्य जीवितम् अहो पुरुषाधमस्य शृण्वन् जनार्दन कथा गुणकीर्तनानि देहेन यस्य पुलकोद्गमरोमराजिः नोत्पद्यते नयनयोर्विमलाम्बुमाला सूत्र नंबर 36 अंधस्य में हृत विवेक महाधनस्य चौरैः प्रभो बलिभिः इंद्रिय नामधेयैः मोह अंधकूप कुहरे विनिपतितस्य देव ईश देहि कृपणस्य कर अवलंबम
अवलम्बम् Line by line. Andhasya me hruta viveka mahadhanasya. अन्धस्य मे हृता विवेक विवेकमहाधनश्च महाधनस्य चौरै प्रभो बलिभिर इंद्रिय नामधेयैः चौरै प्रभो बलिभिः इन्द्रिया नामधेयैः मोहान्धकूपकुहरे विनिपातितस्य मोहान्धकूपकुहरे विनिपातितस्य देवेश देहि कृपाणस्य करावलम्बम् देवेश देहि कृपाणश्च करावलम्बम् 2 lines. अंधस्य मे हृत विवेक महाधनस्य चौरै प्रभो बलिभिर इंद्रिय नामधेयैः अन्धस्य मे प्रभो बलिभिः इन्द्रिया नामधेयैः मोहान्धकूपकुहरे नामधेयगी नामधेयैः मोहान्धकूपकुहरे विनिपातितस्य देवेश देहि कृपाणस्य करावलम्बम् मोहान्धकूपकुहरे विनिपातितश्च देवेश देहि कृपाणश्च करावलम्बम् पूरा श्लोक अंधस्य मे हृत विवेक महाधनस्य चौरै प्रभो बलिभिर इंद्रिय नामधेयैः मोहान्धकूपकुहरे विनिपातितस्य देवेश देहि कृपाणस्य करावलम्बम् विवेक महाधनश्च चौरै प्रभो प्रभो बलिभिः इन्द्रिय नामधेयैः मोहान्धकूपकुहरे विनिपातितश्च देवेश देहि कृपाणश्च करावलम्बम् Translation. O Lord, the powerful thieves of my senses have blinded me by stealing my most precious possession, my discrimination, and they have thrown me deep into the pitch dark well of delusion. Please, O Lord of Lords, extend your hand and save this wretched soul. Beautiful pleading by Kulasekara Alvar. Andasya me hrita viveka mahadhanasya अंधस्य मे हृतविवेक महाधनस्य अंधस्य मे hrita viveka mahadhanasya अन्धस्य हृतविवेक महाधनश्च चौरै प्रभो बलिभिरिन्द्रिय नामधेयैः चौरै प्रभो बलिभिरिन्द्रिय चौरै प्रभो बलिभिरिन्द्रिय नामधेयैः चौरै प्रभो बलिभिरिन्द्रिय नामधेयैः मोहान्धकूपकुहरे विनिपातितस्य
मोहान्धकूपकुहरे विनिपातितस्य मोहान्धकूपकुहरे विनिपातितस्य मोहान्धकूपकुहरे विनिपातितस्य देवेश देहि कृपाणस्य करावलम्बम् देवेश देहि कृपाणस्य करावलम्बम् देवेश देहि कृपाणस्य करावलम्बम् देवेश देहि कृपाणस्य करावलम्बम् 2 lines. अन्धस्य मे हृत विवेक महाधनस्य चौरै प्रभो बलिभिरिन्द्रियनामधेयैः अन्धस्य मे कृतविवेकमहाधनश्च चौरै प्रभो बलिभिर्नामधेयैः अन्धस्य मे हृत विवेक महाधनस्य चौरै प्रभो बलिभिरिन्द्रियनामधेयैः अन्धस्य मे कृतविवेकमहाधनस्य चौरै बलिभिर्नामधेयैः मोहान्धकूपकुहरे विनिपातितस्य देवेश देहि कृपाणस्य करावलम्बम् मोहान्धकूपकुहरे विनिपातितस्य देवेश देहि कृपाणस्य मोहान्धकूपकुहरे विनिपातितस्य देवेश देहि कृपाणस्य करावलम्बम् मोहान्धकूपकुहरे विनिपातितस्य देवेश देहि कृपाणस्य करावलम्बम् पूरा श्लोक अन्धस्य मे हृत विवेक महाधनस्य चौरै प्रभो बलिभिरिन्द्रियनामधेयैः मोहान्धकूपकुहरे विनिपातितस्य देवेश देहि कृपाणस्य करावलम्बम् अन्धस्य मे कृतविवेकमहाधनस्य चौरै प्रभो बलिभिर्नामधेयैः मोहान्धकूपकुहरे विनिपातितस्य देवेश देहि कृपाणस्य अन्धस्य मे हृत विवेक महाधनस्य चौरै प्रभो बलिभिरिन्द्रियनामधेयैः मोहान्धकूपकुहरे विनिपातितस्य देवेश देहि कृपाणस्य करावलम्बम् अन्धस्य मे कृतविवेकमहाधनस्य चौरै प्रभो बलिभिर्नामधेयैः मोहान्धकूपकुहरे विनिपातितस्य देवेश देहि कृपाणस्य करावलम्बम् आज सीखा हुआ श्लोक एक बार मेरे से पारायण होगा, ध्यान से सुन। 34, 35
36. चेतश्चिन्तय कीर्तयस्व रसने नम्री भवत्वं शिरः हस्तावञ्जलिसम्पुटं रचयतं वन्दस्व दीर्घं वपुः आत्मन् संश्रय पुण्डरीकनयनं नागाचलेन्द्रस्थितम् धन्यं पुण्यतमं तदेव परमं दैवं हि सत्सिद्धये. Please resist talking in between. Verse 35. शृण्वन् जनार्दन कथा गुणकीर्तनानि देहेन यस्य पुलकोद्गमरोमराजिः नोत्पद्यते नयनयोर्विमलाम्बुमाला दिक्तस्य जीवितम् अहो पुरुषाधमस्य. Verse number 36. अंधस्य मे हृत विवेक महाधनस्य चौरै प्रभो बलिभिरिन्द्रिय नामधेयैः मोहान्धकूपकुहरे विनिपातितस्य देवेश देहि कृपाणस्य करावलम्बम्. Repeat after me. Hare Krishna, Krishna Krishna, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Rama Rama, Hare Hare. Hare Rama, Hare Rama, Rama Rama, Hare Hare.